तपिनीकलानावाहयामि ऐं ह्रीं श्रीं गं भं धामिनीकलानावाहयामि ऐं ह्रीं श्रीं गं धूम्राकलानावाहयामि ऐं ह्रीं श्रीं गं मरीचिकलानावाहयामि ऐं ह्रीं श्रीं गं धारणीकलानावाहयामि ऐं ह्रीं श्रीं चन्दं रुचिकलानावाहयामि ऐं ह्रीं श्रीं चन्दं शुम्नाकलानावाहयामि ऐं ह्रीं श्रीं चन्दं भोगदाकलानावाहयामि ऐं ह्रीं श्रीं चन्दं विश्वाकलानावाहयामि ऐं ह्रीं श्रीं डं धौल्मीकलानावाहयामि ऐं ह्रीं श्रीं डं धारणीकलानावाहयामि ऐं ह्रीं श्रीं ठं ठं क्षमाकलानावाहयामि आसत्येन रसा नमोशेषेण नमोसमर्प्यञ्च तिर्यणेन सुवितारथेन देवयान् घोटान् पश्यन्नो वसुनीते पुनरुष्मानुचक्षुपुरप्राणमेन देवस्य सूर्यवच्चरन् प्रभुदे प्रयाण स्वस्ति प्राणप्रतिष्ठापनं कुर्यात् तत्र क्रोमि चङ्कुशमुद्रया सूर्यमण्डलतीर्थानां कृष्ण्या मूलान्त्रे मातृकाञ्जपे अम्मा मिमि ममो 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 हाटं छं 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 बम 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 यम रम लम लम शम शम सम हम लम क्षमालिंगं बास्वरूपिणी हजारादिक्षकारान्तं महामातृका देवता मावाहयामि स्थापयामि पूजयामि ओम ओम सोममण्डलाय धामप्रद षोडशकलात्मने महाकामेश्वराङ्कस्थित महाकामेश्वरी स्वरूपिण्यै स्वरूपाय नवायतन रामचन्द्राय शङ्का पात्रामृताय नमः इति शुद्धोदकेन शङ्खमापूर्या